वरदा सर्वजनमे भस्मान यस्व ओम त्रिणिं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनमे भस्मान यस्व ओम त्रिणिं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनमे भस्मान यस्व ओम त्रिणिं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनमे भस्मान यस्व ओम त्रिणिं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनमे भस्मान यस्व ओम त्रिणिं क्लीं ग्लौं गं गणपतये वरवरदा सर्वजनमे भस्मान यस्व ओम वाल्मीकि नमः स्व ओम वाल्मीकि नमः स्व ओम वाल्मीकि मुनये नमः स्व ओम वाल्मीकि नमः स्व ओम श्रीरामचंद्र परब्रह्मणे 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 नमः स्व ओम श्रीं सीताय नमः स्व ओम लक्ष्मणाय नमः स्व ओम भरताय नमः स्व ओम शत्रुघ्नाय नमः स्व ओम ह्रीं हरिमर्कटमर्कटाय स्व ओम ह्रीं हरिमर्कटमर्कटाय स्व ओम ह्रीं हरिमर्कटमर्कटाय स्व इच्छर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुंदराकांडे प्रथम स्वर्ग प्रारंभ इच्छर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुंदराकांडे प्रथम स्वर्ग प्रारंभ ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततो रावणीतायाः सीतायाः शत्रुघ्नः येषु पदुन्वेष्टुं चारणः चिरदावधि स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम दुष्करं निष्प्रदं द्वन्द्वं जकीर्षन् कर्मवारग्रह समितग्रसर्ग्रवोगवां ध्रुवो स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम आधा वैड्योर्वर्णेषु सात्वलेषु महाकल्पः महाबलः धीरशल्यकल्पेषु विचार यदा सुखं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम द्विजान् वित्रास्यन् धीमान् पुरसा पदवान् हरान् मृगान् सुबाहुन् निवक्नान् प्रवृत्तिके श्रेय स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नीललोहितमाञ्चस्तापत्रवण सदाशिदेः स्वभावचित्रचितेः द्वादमे समनं कृतं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम कामरूपिभिराविष्टं विष्णुं सवर्चितेः यक्षकिन्नरगन्धर्वैः देवकल्पैः शिवनगैः स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं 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 सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व आं साधय साधय स्व सा तस्य गिरिवर्यश्च तलेनागवरायते तिष्ठन् कविरन् तत्र अर्धेनागभावो स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सा सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभिः चाञ्चल्यं कृत्वा जकार गमनेमतिं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अंजलिं प्राङ्मुखं कृत्वा पवना आत्मयुञ्जे ततो हे पौर्धेगन्तुं दक्षिणो दक्षिणां दिशं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व प्लवंग प्रवरे दुष्टः प्लवंग प्रवरे दुष्टः प्लवने कृतनित्यः बहुवृद्धेरमुच्चर्तुं समुद्र इव परवसु स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व निष्प्रमाण शरीरस्य ललङ्गेश्वरनमं बाहुभ्यां पीडयामसा चरणाभ्यां च वरदं स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व सा चचाल च मुहूर्तं कविपीडतः तरुणां पुष्पदाग्राणां सर्वं पुष्पसाधयत् स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हैस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व तेन पादमुक्तेन पुष्पवगेन सुगन्धः सर्वतः समृद्धस्थैलो भवो पुष्पयो स्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम तेन उत्तम वीर्येणाभिज्यमानः स पर्वतः सलिलं समृसुं सवामतुं दिवस्व ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः आस्कव्रीं हीस्कव्रीं हौस्कव्रीं हौस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा
पीज्यमानस्तु महिना महेन्द्रस्तेनपरितः रीतिः निर्वर्त्यामसा काञ्चनां जनराजिते स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह गब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ममोच शिलाशैलो विशाला समनशिलाः मध्यमे नर्चिजादुष्टो धूमराज हिर्वाणलः स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह गब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ गिरीणां बीज्यमानैः पीज्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेतु कृते ईश्वरैः स्वाहा ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ सा महासतसंनादः शैलिपीडानुवित्यापुर्दीं पूर्वयमस्तादिच्युपनानजस्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व शिरोभिः पृथ्वी सर्वा व्यक्तसस्तकलक्षणैः ममन्तः भावकं घोरं ददं सुदश्रेः शिला स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय तास्तदा सविधस्ताः कविदिस्ते महासलाः जुजुलो भवगोदिता विभुस्तरसहस्रदाः स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व यानि औषधजालानि तस्मिन् जातान् प्रदे विष्क्नान् विनाकानं नैसे शुभदे विष्णु स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व विचिदेयं गिरिर्भूतैः इति उत्तादपुस्तरः तरस्ताविचिधरातत्मा उत्पेदुसगणे सह स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व पानभूमि अगतम् अत्वा हैममानस भाजनं वात्राणि भारवाणि कर्कान् जरणमयान् स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व लेह्यानि जवच्चानि वट्टानि वंसानि विधानि च आर्षवाणि शर्माणि कनकानि घनगुस्तराणि स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ कुरुतघण्टगणाः क्षेपारक्तमल्याणलेपनाः रक्ताक्षाः पुष्कराश्च गगनं प्रतिवेदने स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व आरुणोपरकेयुरा बरिहार्यधराः स्त्रियः विस्मदासस्पदास्तु आकाशे रमणः सह स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ दर्शयन्तो महाविद्यां विद्याधर महर्षिः सहिता सुत्राकाशे विष्टां चक्रं भरतुं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व शुश्रूभचितां सिद्धां ऋषीणां भवदात्मनां चरणानां सिद्धानां सितानां विमलां रहे स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ओम येष परसंकासोन्मान् मुहूर्तोत्मजातितीर्ष महावेगः समुद्रमकरालयं स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ रामार्थमानरार्थं च चिकीर्षन् कर्मदुष्करं समुद्रस्य परम्पारं दुष्पापं प्राप्तुमिच्छति स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ इति विचित्रा सुस्वा वचस्तेषां महत्त्वनां दा प्रमेयोत त्रिषु प्रतिवनरार्षवं स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ ददुवे च सरोमाणि च कुम्भे च कुचलोपमः ननः सुमानतुं सुमनौतो इधस्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ आनुपूर्वेण वृत्तञ्चालङ्गुलं लोमभिचित्तम् उत्पदिशन् विचिक्षेप पक्षिराजिवोर्गं स्व ॐ आगच्छ ह्रीं क्लीं चामुण्डायै विचैरीं स्व ॐ ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कब्रीं हीस्कब्रीं हूस्कब्रीं हैस्कब्रीं हूस्कब्रीं सह कब्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व ॐ तस्य लाङ्गुलमाविद्ध आत्मवेगश्च उच्चतः दुर्धृजे गरुडे निवार्यमाणो मोर्घः स्व ॐ आगच्छ ह्रीं क्लीं
चामुंडा ये विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सा बहु सस्तं यामसा महापरिगसन्निभो ससाद च कपि काट्यां चरणो सञ्चुको च स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय सा ओम सर्वकार्याणि शीघ्रं साधय सा समुच्चभुजो श्रीमान तदैव सुरोधराम देश सत्वं तदा वीर्या आवेश वीर्यवान् स ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व मार्गमवलोक्यन् दूरार्थ ऊर्ध्वं वृणिधिष्णा रुरोधे हृदया प्राण आकाशावलोक्यन् स ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व पद्यं दृढमुपास्मानं कृत्वा कविकुञ्जरः निकञ्च करुणो हनुमान् उत्पदिष्यन् महाबलः स्व ओम ऐं आगच्छागच्छ ऐं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व वानरान् वानरश्रेष्ठा इदं वचनमब्रवीत् यदा राघवनिर्मुक्तः स्वरस्वसनमिक्रमस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व यच्चेत् गमिष्यामि लङ्कां रावणपालतां नहि दृश्यामि तां लङ्कायां जनकात्मजां स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व अनेनैव हि वेगेन गमिष्यामि सुरालयम् इद्वा त्रिद्वेषता यद्दृष्टामुकृतिश्रमस्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व मध्वा राक्षसराजेन आनिष्यामि रावणं सर्वदा कृतकार्याः येष्यां सहसीतिः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व आनिष्यामि अलङ्कां समुत्पाट् श्रवणं यमुक्त्वा हनुमान् वानरान् वानरोत्तमस्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व उत्पपाताद् वेगवान् विचारेन् सुवर्णमिव जात्मानं मेने स कविकुञ्जरः स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व समुत्पन्न तस्मिन् तु वेगत्तेन गुरुणः समुच्चटवान् सर्वान् समुत्वेद समन्ततः स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व सा मत्तगोष्ठभगान् पादपान् पृष्ठसालनः उत्पानुर्वेगान् जगामलाम्बरे स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व ऊर्वैगोत्तावृक्षा मूर्तं कप्मन्व्यो परिस्थितं दीर्घबन्ध्वानं सबान्धो विवबान्धवा स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व तामूर्वेगोन्मत्ताः सालाः चान्येन गोत्तमानुजग्मनुं तुम्ब सैन्याय महापतिं स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व सा पुष्पदाग्रे सुपुष्पदाग्रे वोहवे वातवे अनितकवे हनुमान् पर्वताकारो भुव अद्भुतदर्शनः स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व ओम सारवन्तोद्येवच्चानमज्जन् लवणांसे पयादि महेन्द्रश्च प्रवता वरुणालये स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व सा नानाकुसुमे कीर्णः कविसाङ्कुरकोरके कुस्सुषवे मेघसङ्कासा गज्योते रेवपर्वतं स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चे ह्रीं स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व विमुक्ताः सस्यवेगेन मुक्ताः पुष्पाणि ते द्रुमाः आवासीर्यन्तु सलिलेन हूर्तो सौहृदो यदाः स ओम आगच्छागच्छायं ह्रीं क्लीं चामुंडा ये विच्चैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय स्व ओम
लोकत्वे नोपन्नता विचित्रं सागरोपतत्रुमाणं विविधमुष्टं कपाय समीरतं ताराचतुर्वाकाशं प्रभो स्महार नमः स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स पुष्पवगेणानवध्येना नानावर्णैर्मानरः बभूव मेघाकाशे वेगैवाकाशे विद्युद्गण विभूषितः स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य भोगोर तस्य वेगसमुदुते पुष्पत्वो हिमदृश्यता ताराभे अभिरामाभिवृत्ताभिरामरं स ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्याम्बरगतो बाहु ददृशते प्रसारतो पर्वताग्रात् परिष्क्रान्तो वञ्चिश्चापन्नगो स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पिबन्नेव भोजाभिः सौर्मालं महारणं पिबा सर्वजाकाशं दुर्दृशे समः कविः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नैरे विप्रकाशते पर्वतस्थो विमानलो स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पिङ्गे पिङ्गाक्षमुच्च बृहदे परिमण्डले चक्षुषे प्रकाशते चन्द्रसूर्यो वातो स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मुखं नास्यादस्य ताम्राया ताम्रमा भवो संध्याया संसृष्टं यदा तत् सूर्यमण्डलं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लङ्के लाङ्गूलं च समावृतं ग्लवमानस्वपदे अमरे वायुपुत्रश्च शुक्रद्रजिवोचितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लाङ्गूलशिखिरेमान् शुक्रसंष्टोल्लात्मजः विरोचितमहाप्रज्ञः परिवेष्टि भास्करः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा स्निग्धे सनाभिधाम्रेणा रराज महाकवे महदाधारतेनैव गिरिगैरिकुदातुना स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य मानसिंहश्चाप्लमानसगरं गच्छान्तर्गते वायु जीवोति विगच्छति स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा के यदा उपदन्तका उत्तरान्ता विनिसृता दुर्शिदे सर्वन्दा च तदा स कविकुञ्जरः स्व ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पातात् पतङ्गसङ्काशो व्यायोतो सुवेगभिः प्रवृत्तिमातङ्गः कक्षायाः विद्यमानः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्व उपरिणा उपरिष्टा शरीरिणा छायाया चावगाढया सागरे मारुतारिष्टो रौरिवा आसीत् तदा कविः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यं देशं समुद्रस्य जगाम समाकवे सा तस्योर्वेगेन सन्मादा एव लक्ष्यते स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सागरस्योर्मिजालानां वृषा शैलवर्ष्णामभिघ्नस्तुमहावेगः पप्लवे स्महाकविः स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कपिवातस्य बलवान् मेघवातस्य निःसृतः स गुरुं निर्घोषं कमयाम सद्पुरुषं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचैरीं स ओम ऐं आं ह्रां ह्रीं रः हास् कव्रीं हीस् कव्रीं हूस्
नैस् कवरे मोस् कवरे मसः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विकिर्चन्नुर्वसालनि बृहन्तिलनामसे पबुलवेगवसार्दूलो विकिर्निवरोदसी स्वा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मेरुमन्त्र संकासान् उत्तान् समार्णवे अतिक्रमान् महाविकास् तरङ्गान् गणयानि वस्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं हीस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य वेगसमुद्धूतं जलं सजलं ददा अम्बरस्तमिव प्राजा शरदाभ्रः विवाहतदं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तेमेनक्रिजूषाः कूर्मा दुश्चिन्ते विवृतः सदा वस्त्रावकर्षे निवा शरीराणि शरीरणां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्लवमानं सुभिक्षादा भुजङ्गा सागरालयः यो मृत्युङ्गुशार्दूलं सुवर्णै इति मे निरे स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा 10 योजन विस्तीर्णा 30 योजनमायुधः छायावानरसिंहश्चाचले चारुतरा भवतु स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा श्वेतापरघनराजीवा वायुपुत्रानुगमने तस्य शे सुशिवे चाया वित्ता लवणाम्बसी स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुशवे सुमहातेजा सुशवे स महातेजा महाकायो महाकवे वायुमार्गे निरालम्बे पश्चिमानि पर्वतः स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यानसो यदि बलवान् वेगेन कुञ्जरः तेन मार्गेण सा द्रोणीकृतवार्णवः स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आपादे पक्षसङ्घानां पक्षराजपव्रजन् अनुमानमेघजालानि प्रकुर्षन् मारुतो यथा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं हीस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पाण्डुरार्णवर्णानि नीलमाञ्चष्टकानि चाकविनाकृष्यमाणानि महाभ्राणचिकाश्रये स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रच्छन्नश्च प्रकाशश्च चन्द्रमाय विलक्षिते स्व ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्लवमानं तु तं दृष्ट्वा प्लवङ्गं तरुतं तथा पौरुषो परशुवर्षाणि देवगन्धर्वदानवाः स्वा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं हीस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तथापनहितं सूर्यः प्लवन्तं मनरोत्तमः शिशिवे च वायुरमकार्यार्थसिद्धये स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं हीस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ऋषिश्च स्वचेन मुलिमानं विहाय सा जगुश्च देवगन्धर्वाः प्रसुन्दमोजसं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नागश्चतुर्षवर्षार्षांसि विधाकगाः प्रेक्ष्य सर्वे सा कविरं ससाविधक्रमं सा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्मिन् प्लवसार्दूले बलवान् अनुमृते इष्ट्वा कुलमानार्थे चिन्तयामः सागरः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः हास् कवरिं हीस् कवरिं हूस् कवरिं होस् कवरिं सः कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साख्यं वानरेन्द्रश्च इति नाहम् अनुमतः करिष्यामि भविष्यामि सर्वोच्चो विवक्षतां स्वा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं सा ओम ऐं आं ह्रां ह्रीं रः
हास कवरिम हीस कवरिम हूस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हा इक्ष्वाकुनादेन सागरेण विवर्जितः इक्ष्वाकुसुजंसायं नावसीदितु भारती स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास कवरिम हीस कवरिम होस कवरिम हैस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदा मया विधातव्यमिश्रमेति दाग्भे शेषं च विश्रान्तः सुखेनाधिपरीक्षति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति कृत्वावधिं साध्वी समुद्रजनमवसे हिरण्यनाभो मैराको वा शीघ्रतमः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा महासुरसंहारां पातालपतलवासनां देवराज्ञा गिरिश्रेष्ठा प्रगसनिवेश स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वमेषाज्ञादिवीर्यणा पुनरोत्पदिष्टतां पातालप्रवेश्य द्वारमावर्च्य स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा धैर्यगूर्ध्वमधिश्चैवा शक्तिस्ते शैलवृत्तं तस्मात् सन्तुयोमित्ता वित्तिष्ठकुरुसत्तमः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं सा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा एष कविधार्तुला तामुपेर्यति वीर्यवान् हनुमान् रामकार्यार्थं विवकर्मा कमाप्लुतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्य साख्यं मया कार्यम् इक्ष्वाकुलवर्तनः मम इक्ष्वाकुपूज्यः परमपूजोत्तमः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कुरु साध्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सदा निवदेर्येत्तु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सलिला दूर्वा उत्तिष्ठा तिष्ठति कविस्तये अस्माक अतिथिश्चैव पूजाश्च प्लवतां भरस्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा श्यामीकर्महारभा देवगन्धर्वसेविता हनुमां च विश्रान्तः तत्शेषगमिष्यते सा एष कविधार्तुला तामुपेर्यते वीर्यवान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काकुत्स्यानुरसंस्याम इदिल्या शिवासनां श्रवेञ्च बलवेन्द्रस्या समीक्षे तमारति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हिरण्यनाभो मैनकोनिसंयो लवणां सह उत्पपात जलात् चूर्णं महाद्रुमा लतायुतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा सागरजलं वित्पाद भुवाप्युत सदा यदा जलधरं दित्वा दीप्तरसे दिवाकर स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा महत्त्वा मूर्तेन पार्वत सरलावृतः दर्श्याम शृंगेण नागरेण सागरेण नियोजितः स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शतकुम्भनिवेक् शृङ्गे सखे निर्मोहर्गे आदिचोसङ्कासे वल्लिकद्विर्वाम्बरं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः हास कवरिम हीस कवरिम हूस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तप्तजम्बूर्धैः शृङ्गे पर्वतसमुत्ततेः आकाशं सहस्रसङ्काशम् अवोत्काञ्चनप्रभं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रः
हास्कव्रीं ह्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा जातोरूपमये शृङ्गे विराजमानये स्वयं प्रभये आदित्य संकासा शोभकृतमस्वा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तामुत्तमसंज्ञेन हनुमान् अग्रदसिदं पज्जेलवणतो यश्च विघ्नोऽयि मिदिरिच्यत स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तमच्चुर्दोमच्चुर्दं महाविगो महागवे पुरसा पतयामसा जीमोतमिव मारुत स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तदा पतिस्तेन कविना प्रदुत्तमः पश्चात् तस्य कविर्वेगं जहारस्य ननन्द च स्वाहा ओम आगच्छागच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ता आकाशगतं वीरम् आकाशे सुमस्थितं प्रीतोष्टमनावक्या अब्रवीत् परदकविं मानुषं दारुणं यन् रूपम् आत्मनशिखरे स्थितं स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दुष्करं कृतवान् कर्म त्वमिदं मनोरोत्तम नैवेद्यमसृङ्गेषु विश्रमस्तु यदा सुखं स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राघवस्य कुले जाते उदिते परिवर्तितः सत्त्वां रभैतयुक्तं प्रत्यार्च्यते सागर स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कुर्ते च प्रतिकर्तव्यं येष धर्मः सनातनः सोऽयं प्रतिकारार्थे तत् समानमार्थे स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तन्निमित्तमनोरहं बहुमानात् प्रचोदितः तिष्ठतं शार्दूला मयि विश्रम्य गम्यतां स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा योजनानां सदञ्जापे कपरेष्कमावृतः तपसा निश्चविश्रान्तः शेषं प्रकृतामधे स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदिदं गन्धवल साधु गन्धवोलबलं भोः तदा सज्जहरिश्रेष्ठा विश्रान्तो अनुगमिष्यसि स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्माकमपि सम्बन्धः कविमुख्यधियास्वे प्रख्यातः त्रिश्लोकेषु महागुणपरिग्रहः स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वेगवन्तः बलवन्तो ये लवङ्गामहृतात्मजा तेषां मुख्यतं मन्ये त्वमहं कपिकुञ्जरः स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अतिथिकिल भुजार्वा प्रकृतो विजानता धर्मं जिज्ञासमानेन किं पुनः सदृशोमहन् स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वं हि देववरिष्ठश्चामरुदस्य महात्मनः पुत्रः सस्य वेगिनः शत्रुजगपुञ्जरः स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पूजिते धर्मज्ञा पूजां प्राप्नोतु मरुतः तस्मात् पूजनीय मे शृणुचाप्यत्र कारणं स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पूर्वं कुरुते के तथा परता भक्षणा भवन्ते अहि जिग्मुदिः सर्वा गरुडानिलवेगनः स्वाहा ओम आगच्छागच्छामि ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं ह्स्कव्रीं सह गभ्रः मम सर्वकार्याणि शीघ्रं साधय साधय
स्वाहा ततस्तेषु प्रजातिषु देवसिंहासहर्षिभः भूतानि च भयं जग्मुः तेषां पतनसंख्यया स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततकृतसहस्राक्षः पर्वतानां सतकृतुः पक्षां सिच्चेद वज्रिणा तत्र तत्र सहस्रशः स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा मम उपागता कृत्वा अज्यमुज्यं यदि विराट् ततोऽहं ससाक्षिप्ता स्वशरेण महत्त्वना स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हिस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्मिन् लवणोतो ये च परीक्षित फलगोत्तमः गुप्तपक्षदेवग्रश्च तव पित्रा विरक्षितः स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हिस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततोऽहं मन्यमानुत्तामन्यो मारुतः त्वया मे सुमन्तः किमुख्या गुणस्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्मिन् वेगवन्ते कार्ये सागरच्वे च प्रीतिं वीतमनाकृतं तवार्स्माकवे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा श्रममोक्षाय भुजाञ्च गृहाण गमिषत्वा प्रीतोऽञ्जुहोमनिश्च प्रीतोऽस्मि तपदर्शनात् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवमुक्त्वा कविश्रेष्ठा तं नगोत्तमब्रवीत् प्रीतोऽस्मि कृतवानित्यं मन्युरेष प्रणीतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हिस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वरिते कार्यकालो मे यः वर्तते प्रतिज्ञायमय तथा न सतान्तिमयान्तरे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इत्युक्ता पाण्डा शैला आलभ्य हरिपुङ्गवः जगामाकस्माविश्य वीर्यवान् परसन्नः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा पर्वतसमुद्राभ्यां बहुमानाभीक्षितः पूजितश्चोपन्नाभि अशीर्वेनलात्मज स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अधोऽर्थं दीर्घमुत्पात्वा हित्वा शैलमहार्णवो पितुपन्धारमस्ताय जगामलाम्भरे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भूयश्चार्धं गतिं प्राप्य गिरीन्तमवलोक्यन् वायुषु निरालम्बे जगाम वाय निरावाय जगाम विमलाम्बरे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हिस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि साधय साधय स्वाहा ताद्वितीयं सर्वदोदुष्टा कर्मसु दुष्करं प्रशंसर्षु सरासर्वे सिद्धाश्च परमार्षे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हिस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा देवताश्च भवानुष्ठाः तत्र स्यास्य सस्यकरणा काञ्चन सुनाभश्च सहस्राक्षसवासवः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उवाच वचनं धीमान् परिदोषात् सगदद्गनं सुनाभं वरदं श्रेष्ठा स्वयमेव सजीवति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डा ये विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रूं रः हास्कव्रीं हिस्कव्रीं हुस्कव्रीं हुस्कव्रीं सहगव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हिरण्यनाभ शैलेन्द्र परिदुष्टोऽस्मदेवसुम् अभयन्ते परीक्षामि तिष्ठसोम यथा सुखं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साख्यं कृताते समहद्विक्रान्त जन्मतः करमतो योजनशतं निर्भयस्य भये सदे स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रामस्तेष हि दूतेन याति दासहृदे हरिः सत्क्रियां कृतोदश्च तोषुतोष दृढं तया स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः प्रहर्षं गत्वा विपुलं मरुदोद्धं देवतानां पतिं दुष्टा परिदुष्टं सदकृतं स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा वै तत्वरस्थलो भुवासुतः सदा हनुमान् च मूर्त्येन यति जक्राम सागरं स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततो देवासु गन्धर्वाः सिद्धाः सर्वमहर्षयः प्रभवन् सूर्यशङ्कासां सुरसां नागमात्रं स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अयं वातात्मजः श्रीमान् फलवते सागरोपरि हनुमान् नाम तस्यत्वं मुहूर्तं विक्रमाचर स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राक्षसं रूपमास्ताय सुघोरं भरतोपं दंष्ट्रा कराळमङ्गाक्षं वक्त्रं कृत्वा नभासमं स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा बलमिच्छामहे ज्ञातुं भूयश्चाच पराक्रमं तां विजुष्ट्योपायेन विषादमागमिष्यति स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवमुक्त्वा सा देवी देवतेव सत्कृता समुद्रमध्ये सरसा विपरीतराष्ट्रां स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सर्वसाध्यानि शीघ्रं साधय साधय स्वाहा विकुरुतञ्च विरूपञ्च सर्वस्य वयावहं फलवमानन्दो हनुमन्ता भूवृत्यै महाचः स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मम भष्टः प्रतिष्ठे स्वाहा ईश्वरेव नरश्वः आत्ममृत्यामि प्रविशेदं मम माननं स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवमुक्त्वा सूर्यो प्राञ्जलिर्वनरश्वः परिविष्टोदनं श्रीमान् इदं वचनमब्रवीत् स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः ओम मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रामो दासरिति नाम प्रविष्टोदण्डकामनं लक्ष्मणेन सह भरतरामैदिः च भार्या स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अन्यकार्यशक्तिश्चाबद्धवैर्यस्य राक्षसैः तस्य सीतावृता भार्या रावणेन यशस्वी स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्याकाशं दूतोऽहं गमिष्ये रामसहस्रात् कौर्तुभारस्य मामस्य साख्यं शिवाश्री स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हैस्कव्रीं हौस्कव्रीं सः गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अथवा मैथिलीं दृष्ट्वा रामं च कृष्णकारणम् आगमिष्यामि देवक्त्रं सत्यं प्रति शृणोमि ते स्वाहा ओम आगच्छ ऐं क्लीं चामुंडायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं उक्त्वा अनुमता सुरसः कवरुणि अप्रवीणाद्वर्त्यम कच्युदोषवरो मम स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यतं ब्रियातुं समुदिच्छ सुरसा वक्यम ब्रीत् बलं जिज्ञा समानवे नागमता अनुमतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रविश्वद्रमित्यागन्तव्यं मनरोत्तम परेशपराधत्तो मम दात्रेत सत्रा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं उक्त्वा सुरज्यो वृद्धो वानरभङ्गवः ब्रवीत् कुरु मे वक्त्रा यन्मे विशिष्यः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एवं उक्त्वा सूर्यो वृद्धो वानरभङ्गवः अब्रवीत् कुरु मे वक्त्रा यन्मे विशिष्यसि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इत्युक्त्वा सूर्यो वृद्धो दस्य योजनमायुधः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः सर्वकार्याणि शीघ्रं साधय साधय स्वाहा 10 योजन विस्तारो बभूवानुमां तदा तां दृष्ट्वा मेघशङ्कासं 10 योजनमायुधं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चकार सुरसा चास्यं 20 योजनमायुधं हनुमान् तदकृतो 30 योजनमायुधः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चकार सुरसा वक्त्रं 24 चतुं बभूवानुमानवीरः 5 योजनश्च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चकार सुरसा वक्त्रं 6 योजनमायुधं तदैव अनुमानवीरः 7 योजनश्च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चकार सुरसावक्त्रम् 8 योजनचितं हनुमान् नचर प्रज्ञो 9 योजनचितः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हनुमान् चकार सुरसावक्त्रं 100 योजनमायुधं तद्दिष्टा व्याधितं तास्यं वायुपुत्र सुबुद्धिमान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दीर्घजिं सुरस्या सुघोरं नरकोपं संक्षिप्यात्मनकायुमुवा अंगुष्ठमात्रकः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सो अभिपत्या च दक्तं निष्पति महाजवः अन्तरिक्षेद श्रीवान् इदं वचनमब्रवीतु स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रविष्ट हे अस्मै इति वक्त्रं दाक्षायिणी नमोस्तुते गमिष्ये यत्र वैदिः सस्यं सुदरस्तव स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तं दुष्टावधारणं चन्द्ररावमुखादिव अब्रवीत् सुरसादिभिः सेन रूपेण वानरं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अर्धसिद्धे हरिश्रेष्ठा गच्छ सोम यदा सुखं समानच्च वैदेही राघवेण महात्मना स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः
हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ता तृतीयं मनोदुष्टा कर्मसु दुष्कर्म साधु साधवति भूतानि परसंसदारिं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिम हिस कवरिम हुस कवरिम हुस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा सागरावनादुश्च अभ्येच्च वरुणालयं जगामाकाशमाभिश्च वेगेन गरुडोपम स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हिस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सेविते वरदानवे पदगे श्रीचेविते चरिते शिखाचार्यैः ऐरावत निषेविते स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सिंहकुञ्जरसार्दूलापतिगौरवाहने विमानैः सुमृत्यामुले समलं कृते स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वज्रासन समागते भवके सुविधे कुरुतपञ्च महाभागे स्वर्गचित्रणं कृते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वैदाव्यभच्चर्दं सेविते चित्रमान्न ग्रह नक्षत्र नरक चारागण विभूषिते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा महर्षिगण गन्धर्वानागच्छमागले निरुक्तिमिले विश्वास निषेवितः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा देवराज गजक्रान्ते चन्दर सूर्यपदे शिवे वितारे जीवलोकश्च वितते ब्रह्मनिर्णिते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पूषसीतावीरे विद्याधरगणैरे जगामाय मारुतो घृतमानि मारुते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा कालागुरु सवर्णानि रक्तवितासितानि च स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कपिनाकृष्यमाणानि महाप्राणिचिकासरे कपिनाकृष्यमाणानि महाप्राणचिकासरे परिविशन्न फलसानिनि निष्पदञ्च पुनः पुनः परिविशा रेवदन्तो भूतानि निष्पदन् परिविशन् सदा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हिस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रुद्रस्यमान सर्वत्र हनुमान् मारुतात्मजः बीजाम्बरं नीलाम्बं लमविट्टिवाद्राट् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लवमानं तुं दुष्टास्मिका नमराक्षे मनसा चिन्तयामसा प्रवृद्धा गमरूपिणी स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अद्य दीर्घस्य कालस्य भविष्यमि यमासिदा इदं हिमे महासत्यं चिरस्य वसमागतं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति सञ्चित्य मनसा छायामस्य समाक्षमत्व छायायां गृह्यमाणायां चिन्तयामस मानरः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हिस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सञ्चित्तोऽस्मि सहसा पङ्गुकृतपराक्रमः परितुलोमेन महतेन मरोरिवसागरे स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास कवरिं हिस कवरिं हुस कवरिं हुस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्रियगोर्धमतस्य वा विश्वमाणा तदकवे तदर्श सा महासत्ता उत्तम नाम स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं
रोम रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं होस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तं दृष्ट्वा चिन्तयामसा मारुति विकृतार्णं कविराजेन गतं सत्पादुद्धरशनं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा छायाग्राहि महावीर्यं दत्तं नत्र संशयः सदा मत्वार्धतत्वेन शिमकार्मत्मार्मति स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा व्यावर्तत महाकायः प्राहुषेविका बलावकः तस्याकायमद्विषा वर्तमान महाकपे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भक्तिं प्रसारयामसा पातालान्तरसन्निभं गणराज विगच्छन्ति वानरं सुमभितृवत्तु स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा ददर्श ततस्तस्या विवृतं सुमुखोन्मुखं कायमात्राञ्च मेधावी मर्माणि महाकवे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तस्या विवृते वक्त्रे वज्रसिंहारणकभिः संक्षिप्त्यात्मकायं पौवा संक्षिप्त्यात्मनं वा निष्ठवाद महाबल स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्येतस्यानि उच्यन्तं चतुर्दुर्षु चतुर्चारिणः गर्स्यमानं यदा चन्द्रं पूर्णं पर्वाणुरावणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः तस्यानकादष्टे मन्मानुत्तिजवान् रः उत्पादवेगेनाम सम्पाद विक्रम स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्वां तु दृष्ट्या च दाक्षायण्ये निपात्य सा कपि प्रवरो वेगात् ऊर्ध्वे पुनरात्मवान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हृता हनुमता पपात विद्राम्बसि स्वयंभुवै हनुमान् षष्ठस्य निपाते तां हतां हनरीणातो पतितां वीक्ष्य सिंहिकां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भूत आकाचारिणी तुमोजुबलवोत्तमं विवच्च कर्म महात्मा सत्वं तयातं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधयर्थभिप्रस्तारिष्टमलताम्र यस्य त्वेतार्चत्वारि वानरेन्द्रे धातव स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दुर्दिरच्चुमदिरच्चुं स्वाकर्मसनसीदिति सताय समावित पूजा प्रतिपन्न प्रयोजन स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा जगामाकस्वाविश्च अनगाश्रमत्कमे प्राप्त भूयिष्ठ भारतो सर्वप्रतिलोकिन् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा योजनानां सदस्यांते वनराजीं ददर्शवतिनित्येव वेदत्रुमभूषितं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दीपं सेकमुश्रेष्ठो अलयोपनार्चा सागरोनुपं सागरोनुपजान् द्रुमान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हूस्कव्रीं सहकप्रः मम सकल सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सागरच्च पत्नीनां मुखानि विलोकयन् सा महामेघसङ्कासं समीच्यात्मना आत्मान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः
नास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा निरुन्धन्त महाकारं मकाकासं चकार मतमानवतुं कायवेर्तुं प्रवेगञ्च मम दुष्टेव राक्षसा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मयि कौतूहलं कुर्याः इति मेने महाकविः तत्सन्निधि सञ्चिप्यं तन्महे दर्शनमं परप्रकृतमापादे वेतमोह युवात्मान् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्त्रोपम संचिप्य हनुमान् प्रकृतो सदा त्रीन् क्रमानुक्रम्य बलवीर्यो हरोहरि स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा चारु नानाविध रूपधारी परं समासज्ज समुद्रतीरं परैरसख्यः प्रतिपन्न रूपः समीक्षितार्थः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदस्यलम्बस्य गिरे समुद्रे विचित्रकुटे निपातकुले सकातिकालगनारिकेले महत्त्रिकुटो प्रथमा महात्मा स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हिस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्तिमूर्तिनि कपिस्तस्मिन् निपातपर्वते विधूय रूपान् मृगयत् बीजान् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा सागरं तु पन्नगायितुं बलेन विक्रम महोर्माल्यं टिपोच धीरे च महोदये सदा ददशलङ्कां रामधीमि वा स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः समाप्तः इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः समाप्तः इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः प्रारम्भः ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा सागरमनादुश्च अधिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां सस्तो ददर्शः स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः पादमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टिः ततस्सा भवो पुष्पयो विधा स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा योजनानां शतं श्रीमान् सीर्याभ्युत विक्रमः अनिश्वसन् गविन तत्र नग्लानमधिगच्छति स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शतन्याहं योजनानां क्रिमीं समोहन्यवे किं मनसागरशान्तं सख्यातं शतयोजनं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सतुभिर्युतां श्रेष्ठा बलतां ज्योतमः जगां वेगबालङ्कालङ्घित्वा महोदधिं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साध्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति जनमध्येन जगाम रघवन्ति च स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शैलान् चतुर्सङ्कीर्णान् वनराजीश्च पुष्पदाः अभिचक्रामतेजस्य हनुमान् प्लवकर्षभः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हिस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तस्मिन् अचले तिष्ठान् वनानि च सा नगाग्रे चेत्तालङ्कां ददर्श पवनात्मजः स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम हिस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सरलान् कन्निकारान् च खर्जूरान् च सुपुष्पितान् प्रियलून् मुसुलिन्दान् च कुडजान् केतकान् अभि स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रियाङ्गून् गन्धपूर्णान् च दीपां सप्तजतां तथा आसनान् कोविदानान् च करवीरान् च सुपुष्पितान् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डा हे विच्चे स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास कवरिम हिस कवरिम हुस कवरिम होस कवरिम सह कवरः मम सर्वकार्याणि
सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुष्पभारनिमित्तं च तथा मुकुलदानभे पादपान् वेगाकिन्नान् पवनदूतमस्तकान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हंसकारणवाकीर्णा वापिः पद्मोत्पलायिताः क्रीडान् विधानं यान् विविधान् जलास्यान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा संदतान् विधैः रोक्षैः सर्वर्थफलपुष्पदैः उज्जनानि च रम्याणि पर्वतो वा उज्जनानि च रम्याणि ददर्श कपुञ्जरः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिगाभिः सपद्माभिः सोत्पराभिः अलङ्कृतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शतावर्णार्धेन रमणेन सुरक्षितां समन्ताविचरदिश्चारक्षे उग्रधन् विभि स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काञ्चनेन और्धारम्यां पराकाडेन महापुरीं गृहैश्चिगुरुसङ्कासे शारदामुदसन्निभे स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पाण्डुराभिपृतोलाभि उच्चावृसमुदां नट्टालका सदा गृह्णामतका तुजुमालिनीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तोरणे काञ्चरी दिव्ये लतापङ्क्तिविचित्रदे दर्शन्मालङ्का देवी देवी पुरी यदा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा गिरिभूर्तिरलङ्का पाण्डुरे भुवने शुभैः ददर्श सा कविश्रेष्ठा पुरमाकाशगं यथा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पालितां राक्षेन्द्रिणा निर्मितां सुकर्णः लभमाने विभागसे ददर्श हनुमान् पुरीं स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वप्रप्रङ्गारजङ्गानां विमलां निवाम्बरां शतघ्निशैलकिशान्तकां अट्टालकवदंसकां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं हैस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मानसेवकृतं लङ्का निर्मिता विस्कृणा द्वारमुत्तरमसज्जा चिन्तयामः समानरः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अखिलासशिखरप्रज्ञम् आलिकन्दिवाम्रं डीमानवाकसे उच्यते भुवनोत्तमैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सम्पूर्णां राक्षे घोरे नागे भगवती वा अचिन्त्यां सुकृतां स्पृष्टा कुबेरजुषतां पुरा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दौष्ट्रिभे भुवि सुरे सोलभट्टासमणिभिः रक्षतां रक्षैकारे कुहामासै विषीरिभस्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्यां च भगीमुक्तां सागरं च निरीक्षतः रावणं च रिपुं घोरं चिन्तयामस वानरः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आगच्छापि हर्यो भविष्यन्ति निरतकाः न हि तेन वैलङ्का शक्त्याच्युतं सुरासुरैः सुरैर्भिः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हास कवरिं हीस कवरिं हूस कवरिं होस कवरिं सह कवरः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इमां तु विश्वां दुर्गालङ्कां रावणपालितां प्राप्यापि सा महाबाहो किं करिष्यति राघवः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अवकाशो न स्वतन्त्रस्य राज्ये अभिगमिते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चतुर्नामेव हि गतिवानराणां महात्मनां वालिपुत्रस्य नीलस्य मम राज्यस्य धीमतः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा एव जीनां वैदिः इति युवतमानवः तत्रैवाचिं दृश्यामि दृष्टां स्तां जनकात्मजां स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततस्यन्ध्यामसा मूर्तङ्गकुञ्जरः गिरिशृङ्गे ततस्मिन् रामाभ्युदये रतः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अनेन रूपेण मया नश्च रक्षामुरे प्रविष्टुं रप्तिरुचिका रक्षागुप्ता कुर्रे बलसमन्वितये स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा उग्रो जसा महावीर्याबलवन्तश्च राक्षाः वञ्चनीया वया सर्वा जानकी ब्रह्मार्गदा स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुंडा ये विचेरिं स्वा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लक्षार्चन रूपेण रात्रो लङ्कापुरी मया प्रविष्टुं प्राप्तकालमे कृतं साधयितुं महत्तु स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां पुरीं तादृशी दुष्टा दुरादर्शं सुरासरे हनुमान् चिन्तयामसा विनीत्य महामोह स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा केनोपायेन पश्येम इति जनकात्मजाम् अदृष्ट्वा रक्षेन्द्रेण रावणेन दुरात्मना स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न विनश्यति गतं कार्यं रामस्य वित्तात्मनः एकामेकस्य पश्येयं रहिते जनकात्मजां स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं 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 सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भूतश्चार्धविभज्यन्ते देशकालविरोधाः विक्लमं दूतमासाज्य तम सूर्योदये यथा स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अर्धान्त अर्धान्ते बुद्धिः निश्चिता न शोभिते घातयन्ति कार्याणि दूताः पण्डितमानः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न विनश्यति कार्यं वैक्यं न कथं भवेत् लङ्घनं च समुद्रश्च कथं न वृथा भवेत् स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मयि दृष्टो द्रष्टवीरामस्य वित्तात्मनः भवेद्वर्धमिदं कार्यं रावणार्थमिच्छतः स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न हि शक्यं कदि साधु अज्ञाते नष्टे अभिराट्यस्वरूपेण किमुतानेन केनचित् स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ह्यहं यतिष्ठामि स्वेन रूपेण स्मृतः विनाशामूर्तिस्यामि बुद्धस्य हि दे स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः हास्कव्रीं ह्रीस्कव्रीं हुस्कव्रीं हुस्कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तदहं सेन रूपेण जन्यामृत सदांगतः लंकादिश्यामि राघवश्चार्धहिते स्वाहा ओम आगच्छ आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रूं रः
स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रावणस्य पुरीं रात्रो प्रविशुतलासुदं विचिन्नन् सर्वं दृश्यां जनकात्मजां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इति संचित्य इति निश्चित्य हनुमान् सूर्यास्तमैकभिः आचकाञ्चे ददा वीर्यो वैदेहि दर्शनोत्सकः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सूर्ये चास्तङ्गते रात्रौ देहं सञ्जीव्यमार्तकः पुरुषधां सकमात्रासन् भुवा अद्भुतदर्शनः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रदोषकाले हनुमान् सूर्णामापुलिच्य वीर्यान् प्रवेशपुरीरम्यां सुभक्तमहापदां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रसादमालावित्तां स्तम्भैः काञ्चनराजितैः शातकुम्भरमये स्वालये गन्धर्वनगरोपमां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सप्तभौमश्च सा तदर्श महापुरीं तलैः स्फटिकसङ्कीर्णे कार्तस्वरे हिरण्मये स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वैडूर्यमणिचित्रैश्च मुक्ताजालभूषितैः तले सुस्मिरतानि भवनाञ्जतर रक्षसां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा काञ्चनानि चित्राणि तोरणानि च रक्षसां लङ्कात्मोदयमसा सर्वतः समनं कृतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अचिन्त्य अद्भुताकारां दुष्टामलङ्कामहागभे आसीत् विष्णो उष्टाश्च वैदेहि दर्शनोत्सकः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हि स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा पाण्डुरोत्तद्विमानमालीं मार्वजिम्बूनदयालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैः बिम्बोलैः समावृतां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चन्द्रोऽपि साज्य विकुर्वन् तारागणे जगतो विराजन् ज्योत्स्नां तेनविततिलकम् उत्तिष्ठते नैक सहस्ररश्मिः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शङ्खप्रभं क्षीरमनार्वणम् उद्गुच्यमानं भवजवासमानं दादरसचन्द्रं साहरि परिवीरं विप्लोयमानं सारसीवहंसं स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे द्वितीयः सर्गः समाप्तः ओम इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे तृतीय स्वर्ग प्रारंभः ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा लम्बशिखरे लम्बे लम्बतो सन्वे सतुमस्ताय मेधावी हनुमान् मुहूर्तात्मज स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा निशलङ्को महासत्त्वा वेशकमञ्जुरः रम्यकाननतो याज्ञां पुरीं रावणपालितां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शारदामुद्रप्रत्यये भवने शोभितां सागरोपनिष्कुष्टां यस्सागरो निलसेवितां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चै ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रैं ह्रूं रः हा स्कव्रीं हि स्कव्रीं हुं स्कव्रीं हुं स्कव्रीं सह गप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सपूसु पुष्टवलघष्टालसङ्घष्टां यथेयुट भावतीं चारुतोर्निर्यां पाण्डुरद्वारतोर्णां स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ओम आगच्छागच्छायं ह्रीं क्लीं
चामुंडायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भुजगां चरतां उत्तां शुभां भगवती वा तां सविद्युत्गणा किरणां ज्योतिर्मार्ग निषेवतां मन्दमार सञ्चारां युधेन्द्र शमरावतीं स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः नास कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शातकुम्भीरमता प्रकारेण अपसमृतां किङ्कणीजाल घोषाभिवत्कावरणङ्कृतां स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा असाध्य सदा वृष्टः प्रकारे वेदवान् विस्मयावृष्टमूर्तिः पुरीमालोक्य सर्वदा स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा यमोनदवेद्वारे वैडूर्यकृतवेदिकै स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वज्रस्फटिकमुक्ताभिमटिकुट्टमूर्छिते तप्ताडुक निर्योहे राजदामल पौंडरैः स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वैडूर्यकृतसोपाने स्फाटिकान्तर्भंसुमे चारु सञ्जीवनोत्पते कमोत्पते शुभै स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा क्रोञ्च पर्वण संस्थै राज्यं त्रिचेयुते तुर्यावर् निर्घोषे सर्वतृप्णता तां स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अश्वोकसारप्रदां तां वीक्ष्य नगरीं तथा कमोत्पुतालङ्कां जहार्ष हनुमान् कपिः स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां समीक्ष्य पुरी रम्यां राक्षाधिपते शुभाम् अनुत्वतां मृत्युपतां चिन्तयामस वीर्यवान् स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं हैस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नेयमन्नी नगरी सख्या दर्शितुं बलात् रक्षता रावणबले युद्धायुधारिभिः स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कुमुदाङ्गदयोर्भवे सुषेणस्य महाकवेः प्रसिद्धेयं भवेद्भूमे महीन्द दिव्योर्भवे स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विभस्वसनुजश्चारे कुशपर्वणः वृक्षस्य केतुमलस्य मम चैव गतिर्भवेत् स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा समीक्ष्यतु महाबाहो राघवस्य पराक्रमं लक्ष्मणं च विक्रान्त अभवत् प्रीतवान् कपिः स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां रत्नवस्त्रोपेतां कुष्ठागारावतंसकां यन्त्रगारस्तरीमुत्तां परमदा विभूषितां स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां नष्टदिम्रां दीप्तै भास्करैः च महाउग्रैः नगरीं राक्षसेन्द्रश्च सा ददर्श महाकपिः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा आदासा अरसार्दूलं प्रवसिन्धु महाबलं नगरी स्वेन रूपेण ददर्श भवनात्मजं स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः हास् कव्रीं हीस् कव्रीं हूस् कव्रीं सः कव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा त्वं हरिवरं दुष्टा लङ्का रावणपालिता स्वयमेवोत्ता तत्र विकृताननदर्शना स्वाहा ओम आगच्छ डिङ्ग्लें चामुण्डायै विचैरीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुरस्तात् कवीर्यस्य वायुसूनो औरधिष्ठदा मुञ्चमाना महानदा अपरि त्वनात्मजं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कस्त्वं केनचित् कार्येण ये प्राप्तो वनालय कथयास्वे यावत् पुराणाधारन्त ते स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शक्यं कलियं लंका प्रविष्टमानरत्रया रक्षिता रावणबलैः अभिगुप्ता समन्ततः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अदा प्रभीत हनुमान् अग्रदिशतं कधीच्छामि तत्त्वं यन्मात्मं वरबुच्छि स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कात्वं विरूपणेन पूर्वदारेव तिष्ठति किमर्थं मां जावरुद्धा निर्भया सुधारणा स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हनुमत् वचनं श्रुत्वा लङ्का सा कमरूपिणी उवाच वचनं कृत्वा पुरुषं वरात्मजं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतिशुदृशा रक्षामनगिरिमिमां स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा न शक्यमवाज्ञया प्रविष्टुं नगरीत्रया अद्य प्राणे परिचिता सुसोनितामया स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वदा पृच्छामि एतत् कृतं मया स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लङ्कायाः वचनं श्रुत्वा हनुमान् मारुतोत्मजः यत्नवान् सा हरिश्रेष्ठः शतशैलिवापरः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा तां श्रीरूपकृतां दुष्टा वानरपुङ्गवः मेधावी सत्वान् प्लवगर्षभः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दृष्ट्यावरि लङ्का षट्प्रकारधूर्णाम् इत्यार्थिं सम्प्राप्ता परं कौतूहलं हिमे स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वनाञ्ज्वालालङ्कायाः कारणञ्च सर्वदोग्रमुख्यानि दुष्टागमनं हिमे स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तस्य तद्वचनं श्रुत्वा लङ्का सा कमरूपिणी भूय पुनर्वाक्यं बभाषे पुरुषाक्षरं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा मामनिज्य दुर्बुद्धे राक्षेश्वर बालितं न शक्यामचित् दुष्टं पुर्यं वानराधमः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततस्य कपशार्दूला उवाच निशाचरं दृष्ट्वा पुरीमिमां मुद्रे पुनर्यास्येदागतं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुण्डायै विच्चे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततः कृत्वा महारथं सा वै लङ्का भयावहं कालेन वानरश्रेष्ठं ताडयामास वेगदा स्वाहा ओम आगच्छ ह्रीं क्लीं
चामुंडा ये विचे ह्रीं स्वा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा साधय साधय स्वाहा तदस्य विशार्दूलोलङ्काया ताडत्वापुरुषं ननाद सुमहानिधुं स्वीर्यवान् भवनात्मज स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तद समर्थ्यमसासो वामहस्तस्य अङ्गुलीः पुष्टिनाभजंगान्नयना हनुमान क्रोधमूर्छित स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पपात सबो विकृतान दर्शन तद हनुमान प्राज्ञं तां दुष्टा विनपातां स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कृपाञ्चाकारधीयस्य मन्यमानो स्त्रियं ददां ततो वै पुरुषसङ्गनालङ्का सागतकदाक्षरं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा वाच गर्वितं वाक्यं नमत लवङ्गं प्रसीद सुमहाबाहो त्रयस हरिसत्तम स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा समये सौम्य तिष्ठन्ति सत्वन्तो महाबलाः आहन्तु नगरी लङ्का स्वयमेव प्लवङ्गं स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा निशितां तया रीरा विक्रमण महाबला विदन्तु तज्ज वै शृणुयामे ब्रवीहि हरीश्वर स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा स्वयंभुवा पुरा दत्तं वरदानं यदा मम यदा त्वं मानरक्षे विक्रामदशमान हेतु स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तया तदा तया विज्ञें रक्षा भयमागतं सहिमे स्वं या प्राप्तो जे तव दर्शनात् स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा स्वयंभू वीदास्यो नाच्यतास्य विक्रमः सीतानिमित्तं राज्यस्यो रावणस्य दुरात्मनः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा रक्षसां चैव सर्वेषां विनाशो उपागतः तत्प्रविशरीशिष्टा पुरीं रावणपालितां विद्युत् सर्वकार्याणि यानि यानि हि वाञ्छसि स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि सुन्दराकाण्डे तृतीयः सर्गः समाप्तः इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे चतुर्थः सर्गः प्रारम्भः ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा निर्जितपुरीं श्रेष्ठां लङ्कां तां गामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अध्वरेण महाबाहु प्राकारे विप्लवे प्रविश्य नगरी लङ्का कपिराज हितङ्कर स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं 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 सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा चक्रे अधपादसव्यं च शत्रूणां सतमूर्तिनि प्रविष्टो सतसम्पन्नः निचायः मारुतात्मजः स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा महापद्मस्थाय पुक्ताविराजितं ततस्तां तां व्रीलङ्कां रम्या ययो कविः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कप्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हसितोत्कृष्टनिनादे तुर्यघोषे परासुरे वज्राङ्गसनिकासिश्च वज्रजालविभूषितैः स्वाहा ओम आगच्छ ह्रीं क्लीं चामुंडा ये विचे ह्रीं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रों रः
नास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा गृहामुखे पुरीरम्य भवासे ज्योरिवामुदये परजजाल तथा अलङ्कारक्षोगण गृहे शुभैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं सा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सदा स्वदुर्दे सिद्धे पद्मसंस्थे वर्तमान गृहे च मे सर्वदा विभूषिता स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तां चित्रमाल्याभरण कविराज राघवार्थं चरण श्रीमान् दातारचरणं च स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः नास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भवनात् भवनं गच्छन् तद्भवनात्मजः विविधाकृतरूपाणि भवनान् तत स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुस्रावा मधुरङ्गितं त्रिस्तान स्वरभूषितं श्रीनाम समुद्धानां देवी अप्सरसां विभ स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः नास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सुस्रवा काञ्चनीनादं नूपुराणां चरिस्त्रं सोपानदां च भवनेषु महात्रां स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा अस्फोटिधननादं च केलितां च ततः सुस्रवा जपतां तत्र मन्त्रान् रक्ष गृहे शुभैः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नीडतां सेवा याद्वानान् ददर्शः रावणस्तस्य भिक्तान् गच्छतो रक्षान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा राजमार्गं समाहुच्य शितं रक्षवलो महत् तदर्शज्मेगुल्मे रावणश्चरान् बहून् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा दीक्षितान् जिट्लान् मुण्डान् गोजनाम्रभस्सः दर्भपुष्टिप्रभरेण अग्निकुण्ड इदां दधा स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा कूटमुत्करपाणि च दण्डायुधरान् एकाक्षये कर्णान् च लम्बोदर पयोधरान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः नास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा करणान् भग्नमुक्तान् च विकटान् वामनां तदा धनिनः खड्गिनी सेवापस सद्गिनिमसलायुधान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा परिघोत्तमस्तान् च विचित्रकवचोज्ज्वलान् नाति स्थूलान् नाति कुशान् नाति दीर्घादि हरस्वकान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नादि घोरान् नादि कुष्ठान् नादि कुब्जान् नवावनान् विरूपान् बहुरूपान् च सुरूपान् सुभक्ष्य स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ध्वजीन् पताकिनी च वा ददर्श विधायुधान् सिक्तवक्षोधां च वा पट्टशासनधारणः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा क्षेपणे पाशस्तान् च ददर्श महाकवेः सुरुक्मिणी च वराभरणभूषितान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा नानावेषसमयुक्तान् यथा स्वीर्यतान् बहून् तेष्ण सोलधरां च वावचिरणी च महाबलान् स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं मोस्कव्रीं सहाकव्रः मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शतसहस्रमव्यग्रम् आरक्षमज्जमङ्गमे रक्षोदनिर्दिष्टं ददर्शान्तपुराग्रतः स्वाहा ओम आगच्छागच्छायं ह्रीं क्लीं चामुण्डायै विच्चेनिं स्वाहा ओम ऐं आं ह्रां ह्रीं रः
हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय सा तदा दुद्गृहं दुष्टमहाटकदोर्णं राष्ट्रेन्द्रविख्याताद्रिमूर्तिप्रतिष्ठितं स्वाहा ओम आगच्छागच्छायं निङ्क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पुण्डरीकवतं साभे परकावृहङ्कतां प्रकुरावृज्यं च ददर्श महाकवे स्वाहा ओम आगच्छागच्छायं निङ्क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा त्रिविष्टपरिवं दिव्यं दिव्यनादिवनात्यं वाजवेशितसङ्गष्टं नात्यं भूषणैः सदा स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हृदावनैमानश्च तदा यगजैः सुवैः वारुणैश्च चतुर्दन्तैः शिताप्रणिचोपैः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा भूषितं रुचे द्वारे पत्ते चमृगवक्षे रक्षितुं सुमहावीर्ये यातु दाने सहस्रशः राक्षसादिवदे गुप्तम् आवेश गृहं कपिः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सा हेमजम्बूनचक्रवालं परामहार्वमुक्ता प्रभूषदान्तं परार्जकलागुणार्चन्द्राक्तं सा रावणान्तपुरमावेश स्वाहा इत्यर्थे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दराकाण्डे पंचम स्वर्ग प्रारंभ ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा ततश्च वञ्चकन्तमत्संसं ज्योत्स्नावितानं मधुन्दमन्तं तदर्शि दिमान् दिवानमन्तं गोष्ठे वर्षं मित्तमेव भ्रमन्तं स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा लोकस्य पापानि विनाशयन्तं महोदधिं च समेधयन्तं भूतानि सर्वाणि महाय विराजयन्तं दादर्शे विसितां वदाभ्यन्तं स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा या भाति लक्ष्मीभिर्मन्दरस्था तदैव तु प्रद्युष्टागरस्था तदैव तु पुष्करस्था ररास्था चारुणिसागरस्था स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा हंसो यदा राजद पंजरस्थः सिंहो यदा मंदर कुंदरस्थः वीरो यदा गर्वित कुंदरस्थः चंद्रापराज तदाम्रस्थः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा सिद्धकुकुत्मानिवृत्तशृङ्गो महाचल श्वेतयोच शृङ्गः हस्तिव जम्बोरदबद्धशृङ्गो रराचन्द्रः परिपूर्णशृङ्गः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा विनष्ट सीतामु तुषारं गो महाग्रहो ग्रविनष्टवङ्गः प्रकाशनित्यो श्रीलङ्को रराञ्चन्द्रो भगवान् शशाङ्कः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा शिलातलं प्राप्य मादामुगेन्द्रो मारणं यदा गजेन्द्रः राज्यं समास्य यदा नरेन्द्रः तदा प्रकाशो वीरराजचन्द्रः स्वाहा ओम ऐं आं ह्रां ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा प्रकाशेन्द्रोदयस्तुदोषः प्रवृत्तरक्षः पुषितास्तुदोषः रामाविरामे ऋतचतुर्दोषः स्वर्गप्रकाशो भगवान् प्रदोषः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा तन्त्रे स्वनः कर्णसुखा प्रवृत्ताः स्वपन्थि नार्याः पद्यभिः सुहृताः नक्तञ्जराश्च तदा प्रवृत्ताः विभुच्य अद्यत्वरौद्रवृत्ताः स्वाहा ओम आगच्छागच्छायं ह्रीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं रूं रैं रों रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सह कप्रहा मम सर्वकार्याणि शीघ्रं साधय साधय स्वाहा पत्तप्रमुक्तानि समाकुलानि रथाः सुभद्रासनसङ्कुलानि वीराः श्रियोजापि समाकुलानि ददर्शि दिमानि सा कपिः कुलानि स्वाहा
ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा परस्परं जातिमक्षमन्ते भुजाञ्च पीनानधिवक्षमन्ते मत्तप्रलापानधिवक्षमन्ते पत्तानि चान्योन्य मधिक्षमन्ते स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा रक्षांसि वक्षांसि विक्षमन्ति गात्राणि कान्तांसि विक्षमन्ति रूपाणि चित्राणि च विक्षमन्ति दृढानि जपानि च विक्षमन्ति स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ददर्श कान्ताश्चल स्वालभञ्चः तदा पुरस्सञ्चः पुनस्वसञ्चः सुरूपोक्ता सदा सञ्चः कुर्ताः पुराश्चापि विनिस्वसञ्चः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा महागजैश्चापि तदा नदद्भिः सुपूजितैश्चापि तदा सुसुद्भिः रराजवीरैश्च विनिस्वसद्भिः रदो वृजाङ्गे रिवनिस्वसद्भिः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा बुद्धिप्रधानान् रुचिरावधानान् संसददानान् जगत्प्रधानान् नानाविधानान् रुचिरावधानान् तदर्शदस्यां पुरी यातु दानान् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ननन्ददुश्चासुचिदान् स्वरूपान् नानागुणात्मगुणान् रूपान् विद्योतमानान् सातदान् रूपान् ददर्शकाञ्च पुनर्विरूपान् स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा ततो विरार्वा सुसद्भव तेषां त्रियानुत्र महानुभव प्रियेषु मानेषु सक्तभव ददर्शतारा इव सुप्रभावा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा श्रियाजुलन्ति सर्वयोगुणा निशोधगणैलमुडोपुडा प्रसिद्धकाले प्रमुदोपगुणा स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अन्याः पुनः आत्मलोभिष्टाः तत्र प्रियांगे शुकभविष्टाः भर्तः प्रियुधर्मपरानिष्टाः दर्शधीमान् मथनाभिष्टाः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा अपावृणाः काजराजवर्णाः काञ्चिस्परार्जसपनिवर्णाः पुनश्च काञ्चिस्सलट्वर्णाः कान्तप्रवीणा रुचिराङ्गवर्णाः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हीस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा तत्प्रियान् पराभिमनोभिरामान् सुप्रीतिक्ता पृथिवीक्षरमाः कुर्हेषु वृष्टाः ब्रह्माभिरमाः हरप्रवीरा ददर्शनमाः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा चंद्रवक्राः चंद्रप्रकाशिश्च वक्राः हि वक्त्रमालाः वक्राक्ष वक्ष्याश्च सुनेत्रमालाः विभीषणानां च ददर्शमालाः सदकृतानां विचारमालाः स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा दत्ते विजितां रसां जातां स्पधिस्तुते राजकुले प्रजातां लतल्ना लता प्रपुन्नां उषाध्यातां तदर्शतन्वीं पुरसां जातां स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा सनातने वर्तिनो सर्वनिष्ठां रामेश्वरां तमदनाविष्टां भर्तुर्मना श्रीमधुनु प्रतिष्ठा प्रविष्टां श्रीभ्यो वराविश्च तदा विशिष्टां स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा उष्णोऽर्धदां स्वानुसरदास्त्रगण्डीं पुरा वरोरत्तनिष्करगण्डीं सुजातवृक्षाभिरक्तगण्डीं वने प्रवृत्ता मेवनेलकण्ठीं स्वाहा ओम आगच्छ ऐं ह्रीं क्लीं चामुण्डायै विचेरिं स्वाहा ओम ऐं आं ह्रां ह्रीं ह्रूं रः हास्कव्रीं हीस्कव्रीं हूस्कव्रीं हूस्कव्रीं सः कफ्रः मम सर्वकार्याणि शीघ्रं साधय स्वाहा